तर्हि आदौ तत्र प्रार्थना इत्युक्ते ध्येयमन्त्रस्य श्लोकाः। प्रथमं श्लोकम् अहमेव वदामि। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। तत्र द्वितीयं श्लोकं जयन्ती रघुनाथ भगिनी। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। सम्यक्। तत्र तृतीयं श्लोकं शिवमहोदय म्यूट् मध्ये अस्ति महोदय। न श्रूयते शिवमहोदय। इदानीं श्रूयते। वदतु। संस्कृतेन कृते जीवन संस्कृतेन कृते जन आत्मानोऽहं मन्ये वन्दे संस्कृतमातरम्। तत्र संस्कृतस्य कृते जीवन इति भवति। तस्य कृते धन्यवादः। तर्हि चतुर्थं श्लोकं नित्या भगिनी। हिंदु धर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननु कुर्याम विश्वं शान्ति समन्वितम्। सम्यक्। तर्हि सर्वं कुशलं सर्वत्र सर्वे सम्यक् सन्ति गृहेषु अत्र अत्र अस्माकं गृहेषु सम्यक् सन्ति भारते अपि सर्वे कुशलिनः। आं महोदय। उत्तमम् उत्तमम्। तर्हि तत्र गतसप्ताहे तत्र किं जातम् इति कृष्णचैतन्य इति आगतवान् वा अत्र नास्ति। सो तर्हि जय कृष्णन् भवतः नाम्नि अपि कृष्ण इति अस्ति। सो भवान् तत्र गतसप्ताहे एषः कृष्णचैतन्यः गृहपाठः कः इति किञ्चित् प्रेषितवान् सन्देशरूपेण। तत्र प्रथम अंशः कः पठतु। अभ्यासपुस्तके 18.1.1 पाठे संख्यावाचक लिंगभेद नियमाः सन्ति। तस्य नियमाः पुनः एकवारं पठतु अभ्यासन् अपि करोतु। सम्यक्। अत्र प्रथमं तत्र सेक्शन 18.1 इति आसीत् अभ्यासपुस्तके। तत्र संख्या क्षम्यताम् किञ्चित् कासः आगतः। अस्तु तर्हि तत्र कासः कासते बालकः बालकः कासते कासबाधः इति। अस्तु तर्हि तत्र सेक्शन 18.1 मध्ये तत्र संख्या न श्रूयते महोदय। अभ्यासं कुर्वन्तु इति इत्युक्ते तत् अभ्यासं वयं स्वीकृतवन्तः गृहपाठरूपेण। तत्र एकमिति भवति। सो भवन्तः पठितवन्तः वा 18.1 अभ्यासपुस्तके सेक्शन 18.1 आम् अथवा न? आम् सर्वे करणीयं। यदि न कुर्वन्ति न इदानीं तत्र मन्दिरं गच्छामः ते सर्वे वदन्ति नमस्कारं कुर्वन्तु इति। इदानीं मङ्गलारती अभवत् इत्यादिकं
यदि केचन कुर्वन्ति केचन न कुर्वन्ति मीन् तत्र दोषः अस्ति दोषः नास्ति इति किमपि नास्ति परन्तु प्रायः ये नमस्कारं कुर्वन्ति ते तत्र तेन प्रायः कोऽपि लाभः स्यात् तत् प्राप्नुवन्ति ये नमस्कारं न कुर्वन्ति तत् तं लाभं न प्राप्नुवन्ति आम् अत्रापि तथैव गृहपाठं कुर्वन्ति ततः कश्चित् लाभः अस्ति यदि गृहपाठं न कुर्वन्ति सः लाभः न भवति कः लाभः अग्रे कदाचित् यदा भवन्तः सम्भाषणं कुर्वन्ति अथवा तृतीयवर्गं गच्छन्ति तत्र शिक्षकः पृच्छति अस्तु कति शिक्षकाः सन्ति भवन्तः वदन्ति एकं शिक्षकः अस्ति तर्हि सः शिक्षकः जानाति ओ एषः जनः सेक्शन 18.1 न पठितवान् अथवा भवन्तः उदाहरणं कोऽपि छात्रः कति शिक्षकाः सन्ति झटिति वदति एकः शिक्षकः अस्ति अथवा तत्र पुरुषः शिक्षकः पुरुषः नास्ति स्त्री अस्ति एका शिक्षिका अस्ति इति वदति तदा सः शिक्षकः जानाति ओ एषः सेक्शन 18.1 गृहपाठं कृतवान् अथवा कृतवती इति अवगतं सः एव लाभः भवन्तः एव चिन्तयन्तु यदा भवन्तः L3 वर्गं गच्छन्ति तत्र शिक्षकस्य पुरतः एतं विषयं जानामि इति यदि भवतां मनसि भवति तर्हि भवन्तः पठन्ति सः लाभः न डजन्ट् मैटर् टु मी एकं शिक्षकः इत्येव वदामि सः चिन्तयतु मम कृते कापि बाधा नास्ति इति भवन्तः चिन्तयन्ति तथैव भवति चिन्ता नास्ति अवगतवन्तः किल सो एकमिति भवति इदानीं कोऽपि वदतु तत्र पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे शीघ्रम् एकमिति संख्या एकः एकः बालकः एका एका बालिका एकं एकं पुस्तकम् एकं द्वारम् एकं गृहम् उत्तमं सो तथैव यत्किमपि भवतु एकरीत्या एतदस्ति किल 18.1 अस्ति एतेन सह पुनः भवन्तः तत्र गच्छन्तु कुत्र 1.3 गच्छन्तु 1.3 पुटसङ्ख्या 6 उत्तमः प्रयोगः भवति कंबाइनिंग 18.1 with 1.3 and 4.1 अपि अस्ति तत्र किं भवति उदाहरणं वदन्तु शीघ्रं शीघ्रं वदन्तु दर्पणः दर्पणः एकः मञ्चः तथा न गच्छामः वयं डायगनली गच्छामः एकः दर्पणः पादत्राणम् एकं पादत्राणं गमनिका एका जवनिका इदानीं जंप कुर्मः दूरवाणी एका दूरवाणी मंचः मंचः एकः मञ्चः कथं एकं कङ्कतं यानपेटिका अवगतवन्तः उत्तमं तो तत्र यदा संख्या 2 इति भवति तत्र वयम् उक्तवन्तः तत्र तु वयं द्वयम् इति किञ्चित् सफिक्स् रूपेण योजयामः इति सो बालकः इति भवति तत्र किं कुर्मः तस्य मूलशब्दः यद् भवति बालक तदेव स्वीकुर्मः बालकः न बालकः इति पदं प्रथमाविभक्ति एकवचने तद् भिन्नं बालक इति मूलरूपं तत् स्वीकुर्मः तत्र द्वयमिति योजयामः योजयित्वा एकमेव पदं बालकद्वयम् इति स्पेस् न भवति यदा लिखामः तत्र अन्तरा न भवति मध्ये तत्र बालकद्वयम् इति वदामः बालकद्वयं बालिका भवति बालिकाद्वयं वाहनं भवति वाहनद्वयं वाहनम् इति पदं तद् भिन्नं
तत्र तु वाहनद्वयमिति। सो पुनः इदानीं 4.1 गच्छामः। 4.1 गच्छन्तु। पुटसङ्ख्या भवति 18 18। चषकः एकः चषकः चषकद्वयम् चषकद्वयम् एकः तद् पास्ट् टेन्स् पात्रं पात्रद्वयम् पात्रद्वयम् अग्निपेटिका अग्निपेटिकाद्वयम् दर्वी दर्वीद्वयम् दर्वीद्वयम् घटः घटद्वयम् मिश्रकम् मिश्रकद्वयम् अग्नि अनिलचुल्लिः अनिलचुल्लिद्वयम् अनिलचुल्लिद्वयम् उत्तमम् आधानिका आदानिकद्वयम् आधानिकाद्वयम्। सो तथैव यदा संख्या 3 इति भवति यथा एकमिति आसीत् तथा अत्रापि लिङ्गभेदः भवति। यथा एकः एका एकमिति आसीत् तथा यदा 3 भवति तत्रापि लिङ्गानुसारं पदत्रयं भवति। पुल्लिङ्गे त्रयः त्रयः स्त्रीलिङ्गे तिस्रः तिस्रः तत्र 3 इति 3 वयं जानीमः आङ्ग्लभाषा 3 तदेव। स्रः सकारः रेपः अनन्तरं विसर्गः तत्र स्रः इति तिस्रः इति भवति। अनन्तरं नपुंसकलिङ्गे त्रीणि इति भवति। महोदय एकः प्रश्नः अस्ति किमर्थम् एकः श्लोकः अस्ति वा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके त्र्यम्बके किमर्थं त्र्यम्बके क्षम्यतां अत्र प्रथमं तु तत्पूर्वं मम दोषः कृतः अहं न जानामि 3 इति उक्तवान् 3 न तिस्रः ति एव तत्र रेपः नास्ति न जानामि तत् किं जातं मम इति तिस्रः चतस्रः तिस्रः क्षम्यतां तत्र एवमेव मिस्टेक् अभवत् मम 3 इति आङ्ग्लभाषया वक्तुम् इष्टवान् तिस्रः इति किमपि उक्तवान् तिस्रः इति ति अस्तु महोदय वदतु भवान्। अंबिका शब्दं स्त्रीलिङ्गशब्दं वा महोदय? सत्यं किमर्थं त्र्यम्बिके तिस्रम्बिके न तत्र किं भवति तद् भिन्नं तद् तु तत्र किं भवति त्रयाणाम् अंबिकानां समाहारः त्रयम्बिका इति भवति किमपि तद् किमपि भवति तत्र अहमपि न स्मरामि तत्र समासपुस्तकं दृष्ट्वा वक्तव्यं तत्र त्रि अंबिका सो इत्युक्ते मातृवत् सा देवी भवति तत्र तस्यां देव्यां तिस्रः शक्तयः सन्ति तत्र यथा उदाहरणं सरस्वती लक्ष्मीः पार्वती त्रयाणां तिसॄणां देवीनां तत्र समाहारः एकत्र वर्तते तदर्थमेव त्रि अंबिके त्रयंबिके तत्र किं भवति सन्धिः भवति त्रि इति अस्ति किल तत्र तु अन्ते किमस्ति त्रि ई अस्ति दीर्घ ई जानकी इव अंबिका अथवा अंबिका इति चिन्तयामः इदानीम् अस्तु वा तत्र प्रथमम् अक्षरं किम् अ सो यदा ई अस्ति अनन्तरम् अ आगच्छति तत्र किं भवति तत्र आ स्थाने य आगच्छति यकारः आगच्छति यकारः गच्छति यकारः आगच्छति सो अत्र किं जातं क्षम्यताम् अद्य किं जातं न जानामि प्रायः अहं किमपि पीतवान् तेन दोषान् कुर्वन् अस्मि प्रायः तत्र सम्यक् एव पीतवान् तत्र एतद् तुलसी कषायं पीतवान् किमर्थम् एवं वदामि न जानामि मे बि अहं तामसिकः जनः स्याम् तदर्थमेव यदि तुलसी गच्छति किमपि करोति प्रायः भवतु नाम तत्र किं वक्तुम् इष्टवान्
त्रि अत्र इ इति अस्ति, आ अस्ति, ई स्थाने यकारः आगच्छति। पूर्वं किम् उक्तवान् स्मरामि इदानीम्, ई तत्र या आगच्छति। सो तत्र किं जातं, तकारः रेपः रकारः अनन्तरम् इ इति अस्ति, अक्षरत्रयम् अस्ति त्रि इत्यत्र। सो तकारः रेपः इ अस्ति किल, इ स्थाने यकारः आगच्छति। तत्र किं भवति, ता रा या क्रिय क्रिय इति अभवत्। अनन्तरम् आ अस्ति, आ आगच्छति, क्रिया इति भवति। अवगतं, तत्र व्यञ्जनत्रयम् अस्ति। वयं चिन्तयामः रशियन्स् अथवा इत्यादयः, तेषां नामनि बहूनि कान्सोनेण्ट्स् भवन्ति इति। अस्माकमपि तथा भवति कदाचित्, परन्तु अस्माकं किं भवति, यथा समन्वयः भवति तथा भवति अस्माकं। अस्माकं संस्कृतेन यदा व्यञ्जनानि तत्र एकं व्यञ्जनं पुनः अनन्तरं इतोपि एकं व्यञ्जनम् आगच्छति, तत्र समन्वयः भवति। श्रिय तत्र तु तत् चलति, अन्यत् किं तत्र तकारः रकारः ककारः न भवति, तथा उदाहरणं। तदेव किञ्चित् तत्र भेदः भवतु, नाम तत्र त्र्यम्बके इति तथा भवति। अवगतम्? अवगच्छामि। सत्यम्। अस्तु, तथैव तत्र एतदपि अस्ति किल, तत् किं महामृत्युञ्जय स्तोत्र, तत्रापि त्र्यम्बकं यजामहे इति तत्रापि आगच्छति। अस्तु, सो त्रीणि इति तत्र तु त्रयः तिस्रः त्रीणि इति भवति। सो तत्रापि इदानीं किं कुर्मः, वयं पुनः 1.3 गच्छामः। इदानीं तु संख्या त्रीणि अस्तु वा, तदनुगुणं भवन्तः वदन्तु। विद्युद्दीपः, त्रयः विद्युद्दीपः, विद्युद्दीपाः, दीपत्रयम्, त्रयः त्रयः विद्युद्दीपः, त्रयः विद्युद्दीपाः, तिस्रः विद्युद्दीपः। I think Mahodaya got cut. मम वैफै इश्यू अस्ति, श्रूयते वा? श्रूयते, अद्य श्रूयते। किं करोमि, इंटरनेट नास्ति इति वदति, परन्तु श्रूयते किल? आम्, श्रूयते महोदय। कथम्? अस्तु, पश्यामः, किमपि मम वैफै गच्छति आगच्छति न जानामि। अस्तु, भावचित्रं त्रीणि संख्या। त्रीणि भावचित्राणि, पाञ्चालिका, पाञ्चालिकाः। तो अत्र पूर्वं वयं त्रयम् इति यथा द्वयं तथा चिन्तितवन्तः। सो त्रयमपि भवितुम् अर्हति। यदा वयं सम्भाषणं कुर्मः त्रयम् इति वदामः, बालकत्रयम् इति तथा। सो तत्र 4.1 गच्छामः, तत्र त्रयम् इति योजयित्वा वदन्तु, अस्तु वा? 4.1 मध्ये मन्थानः, मन्थानत्रयं, छुरिका, छुरिकात्रयम्, भाष्पस्थाली, बाष्पस्थाली त्रयम्। तथैव तत्र पेषकं,
अवगतवन्तः। तथैव तत्र चत्वारि इति संख्या, तत्र तु त्रिषु लिङ्गेषु कानि पदानि? चत्वारः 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 चतस्रः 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 चत्वारि चत्वारि चत्वारः चतस्रः चत्वारि इति पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे भवन्ति पदानि। सो पुनः 1.3 गच्छामः। करदीपः चत्वारः चत्वारः करदीपाः चत्वारः करदीपाः। तत्र वातायनं चत्वारि वातायनानि वातायनानि चत्वारि चत्वारि वाहनानि वातायनं क्षम्यतां वातायनानि मापिका चतस्रः मापिकाः। सो तत्र चत्वारः चतस्रः चत्वारि इति तत्र लिङ्गभेदानुगुणं तत्र पदानि भवन्ति। यथा द्वयं त्रयम् इति तत्र योजितवन्तः तथा अत्रापि चतुष्टयमिति योजयितुं शक्नुमः। तो तत्र चतुष्टयमिति भवति चेत् केवलं सफिक्स् रूपेण योजयामः। वदन्तु इदानीं। करण्डकः चतुष्टयं तत्र ठान् अल्पप्राण चतुष्टयम् इति महाप्राणानां चतुष्टयं। सिक्थवर्तिका सिक्थवर्तिका चतुष्टयम् एकमेव पदं मध्ये स्पेस् इत्यादिकं न भवति। अनन्तरं द्रोणी चतुष्टयं पुष्पं पुष्पचतुष्टयम्। इदानीं परश्वः गणेशचतुर्थी भवति। तन्निमित्तं भिन्नानि पुष्पाणि वयं आनयामः किल। तत्र मल्लिकापुष्पं अनन्तरम् अत्र किं किं लभ्यते अमेरिका देशे। तत्र तु भारते तु भिन्नानि पुष्पाणि, परन्तु अमेरिका देशे तानि पुष्पाणि न उपलभ्यन्ते। अत्र तु मल्लिकापुष्पं लभ्यते, पाटलपुष्पं लभ्यते। किं चम्पका कुसुमं सेमन्तिका सेमन्तिका पुष्पं लभ्यते। जम्पाकुसुमम् अस्तु। मन्दारपुष्पं वा तत्र? सो एवं तत्र भवन्तः किं कुर्वन्तु, भवतां अत्र केषु गृहेषु तत्र भवन्तः पुष्पाणि तत्र पुष्पाणां सस्यानि सन्ति भवतां गृहेषु कुत्र कुत्र अस्ति? कस्यापि गृहे अस्ति वा? अस्तु, जयन्ती भगिन्याः गृहे अस्ति। किं किम् अस्ति जयन्ती भगिनी? महोदय हाइबिस्कस तस्य हाइबिस्कस तत्र किं वदन्ति तदपि कन्नडभाषायां जानामि, परन्तु तत्र जपाकुसुमं वा? अस्तु, जपाकुसुमम् अस्तु। मल्लिका अस्ति। मल्लिका अस्ति। अन्यत् किमपि अस्ति वा? विशेषं किमपि तादृशं? मैग्नोलिया अस्ति भवत्याः गृहे। अस्तु, अन्यस्य गृहे? जयकृष्ण महोदय, भवतः गृहे किम् अस्ति? मल्लिकापुष्पम् अस्ति। अस्तु, चित्रा भगिनी भवती अपि? पुष्पं नास्ति, तुलसी पुष्पं नास्ति। अस्तु, अन्यस्य कस्यापि गृहे अस्ति वा? कैलिफोर्निया जनाः सन्ति वा भवतां गृहे? प्रायः भवन्ति। मम गृहे शुगर् केन् अस्ति महोदय। पश्यतु श्रीनिवास महोदय, भवान् आन्ध्रप्रदेशीयः वा? आन्ध्रतः आगतवान् वा? आम् महोदय। गोदावरीतः? आम् महोदय। पोङ्गल् समये भवतस्य गृहम् गमिष्यामि। सम्यक् सम्यक्। तर्हि
अस्माकं कृते अपि ददातु। सम्यक्, उत्तमं। तत्र इक्षुदण्डः इति वदामः। शुगर् केन् नाम इक्षुदण्डः। तदर्थमेव रामस्य वंशः इक्ष्वाकुवंशः। किमर्थम् इत्युक्ते तेषां बहु आसीत् इक्षु क्षेत्राणि तत्र दशरथ तेषां कोसलदेशे तदा अधुना भवति वा न जानामि तत्र, परन्तु पूर्वं तत्र तदर्थम् इक्ष्वाकुवंशः तेषां इक्षुदण्डः। सो तत्र किं वदामः? सो एवं तत्र लिङ्गभेदः भवति तत्र। अस्तु वा? उत्तमम्। अनन्तरं द्वितीयांशः कः ये कृष्णमहोदय? प्रथमा तिथि, द्वितीया तिथि, तृतीया तिथि, चतुर्दशी, पौर्णमी इत्येतानि दिने आगमने पर्वदिनानि योजयन्तु। अस्तु। तत्र तत्पूर्वम् अत्र प्रथम अंशः यः अस्ति अभ्यासपुस्तके 18.1 पाठे भवतु नाम संख्यावाचकलिङ्गभेदनियमाः सन्ति। तत्र किमस्ति? संख्यावाचक इति अस्ति, अनन्तरं स्पेस् अस्ति। इदानीं संख्यावाचक इति लिखामः। कोऽपि वदति संख्यावाचक, तत्र भवन्तः का विभक्तिः इति वदन्ति? तत्र का विभक्तिः? प्रथमाविभक्ति। नो, प्रथमाविभक्तिरूपं किं? वाचकः रामः। रामः इति भवति। संख्यावाचक इत्युक्ते प्रातिपदिकम् अस्ति। प्रातिपदिकं भवति अथवा सम्बोधनारूपं भवति। परन्तु अत्र संख्यावाचक इति सम्बोधनरूपम् अपेक्षितं वा? न। इदानीम् अवगच्छन्ति वा किं जातं जायमानमस्ति? एतादृशं किं वदामः? अनाथशिशुः इति वदामः। यत्र यत्र किमपि तत्र कोऽपि शब्दः भवति, शब्दस्य तत्र विभक्तिरूपं यथा अपेक्षितं तथा न भवति, तदा तत् पदं किं भवति? अनाथशिशुः इव भवति। विभक्ति तत्र योजनीया। यदि विभक्तिं योजयितुं न जानीमः इत्युक्ते का विभक्तिः, रूपं किम् इत्यादिकं, तत्र सुलभः मार्गः कः? समस्तपदं। तत्र स्पेस् आवश्यकं। संख्यावाचकलिङ्गभेदनियमाः एकमेव पदम्। अवगतम्? यदि भवन्तः तत्र स्पेस् योजयन्ते तत्र समस्या आगच्छति। का समस्या? अनाथत्व समस्या इति समस्या। अवगतम्? सो उदाहरणं तथैव तत्र लिङ्ग इति अस्ति। लिङ्ग इति किं? वयं लिङ्गं न जानीमः, लिङ्गानि इति जानीमः, लिङ्गे इति जानीमः, लिङ्गेषु इति रूपाणि जानीमः। लिङ्ग इत्युक्ते किं? प्रातिपदिकम् अथवा सम्बोधनरूपं वा अपेक्षितं न? तदर्थमेव वयं यदा कदापि वयं लिखामः यथा योग्यं विभक्तिं योजयामः। यदि यथा योग्यं विभक्तिं योजयितुं न जानीमः इत्युक्ते अस्माकं किमपि भवतु, रूपं न जानीमः अथवा अस्माकं सङ्कोचः, लिखामि चेत् सम्यक् भवति वा न वा, तदा सुलभः मार्गः कः? समस्तपदम्। अवगतम्? अफ्कोर्स् समस्तपदं तत्रापि सर्वत्र समस्तपदं कर्तुं न शक्नुमः, विचिन्त्य करणीयं भवति। परन्तु कथञ्चित् वयं समस्तपदं वक्तुं कथञ्चित् अस्माकं स्वभावः अस्ति। इत्युक्ते कथं वदामः, स्वाभाविकतया आगच्छति तद्, विना दोषम् आगच्छति। किमर्थम् इत्युक्ते किमर्थं जानन्ति वा? समस्तपदं नाम एकरीत्या व्याकरणे शार्ट्कट् अस्ति। वयं तु शार्ट्कट् प्रियाः किल? मानवः इत्युक्ते शार्ट्कट् प्रियः, सर्वदा तस्य ब्रेन् सर्वदा शार्ट्कट् एव इच्छति। तदर्थमेव समासः समस्तपदं स्वाभाविकतया आगच्छति। अवगतं? परन्तु यदा लिखामः अवधानं दद्मः। अस्तु वा?
सो तत्र अत्र किं करणीयमासीत् पाठे संख्यावाचक यदि तत्र वयं कदाचित् एवं चिन्तयामः अस्माकमपि भ्रमः भवति अथवा यदा लिखामः अपरः जनः पठति किल दीर्घं पदं पठितुं कष्टम् अनुभवति अथवा सः न जानाति किमर्थम् एवं लिखितवान् इति तत्र किं कुर्मः इतोपि एकं शार्ट्कट् समस्तपदे एव हैफन् लिखामः हैफन् इत्युक्ते समस्तपदम् इत्येव भवति परन्तु अस्माकं स्तरे यदा वयं किञ्चित् प्रगतस्तरं गच्छामः तत्र न लिखामः अस्मिन् स्तरे संख्यावाचक हैफन् लिङ्ग हैफन् भेद हैफन् नियमाः इति लिखितुं शक्नुमः अवगतम् समस्तपदमेव परन्तु तत्र समासः अस्ति इति द्योतयितुं पृथक् नास्ति पदं तत्र अन्यैः पदैः सह अस्ति इति वक्तुं सूचयितुं हैफन् योजयामः अस्तु वा अस्तु संख्यावाचक लिंग भेद नियमाः सन्ति लिंग तत्र तु अनुस्वारः न भवति तत्र किं भवति किं भवति पञ्च कका कवर्गस्य कवर्गस्य अक्षरम् सो तत्र कुत्र अस्ति अभ्यासदर्शिनी पुटसंख्या 35 तत्र अस्ति 35-36 मध्ये भवति पाठसंख्या 6 पुटसंख्या 35 तत्र अस्ति लेखने नियमाः इति किमर्थं वदामि पुनः विभक्तिवल्लरी वर्गम् आगतवन्तः अभ्यासदर्शिं समापितवन्तः परन्तु न विस्मरामः पुनः पुनः तत्र गन्तव्यम् अस्तु सम्यक् महोदय यदि एतत् वाक्यं विभक्ति अनुसारः लेखिष्यामि तदा पाठे संख्यावाचकः लिङ्गः भेदः नियमाः सन्ति अस्ति वा न हाँ तदर्थमेव तत्र किं करणीयमस्ति क्रियापदं किं सन्ति हाँ इदानीं किं कुर्मः सन्ति इति मास्तु अस्ति इति चिन्तयामः एकः नियमः इति चिन्तयामः एक एव नियमः इति चिन्तयामः नियमाः न एकः नियमः इति चिन्तयामः अस्ति इति क्रियापदं कः अस्ति अथवा किम् अस्ति नियमः अस्ति नियमः अस्ति इति अभवत् इदानीं नियमः कुत्र अस्ति 18.1 पाठे अस्ति इदानीम् अभ्यासपुस्तके 18 पॉइंट मास्तु इदानीं तद् क्रॉस आउट कुर्वन्तु सुलभं कर्तुम् अस्तु पाठे नियमः अस्ति अस्ति इति क्रियापदं किम् अस्ति नियमः अस्ति नियमः कुत्र अस्ति पाठे अस्ति पूर्णवाक्यं पाठे नियमः अस्ति अथवा नियमः पाठे अस्ति तथा अस्तु नियमः पाठे अस्ति अथवा पाठे नियमः अस्ति हाँ कः नियमः संख्यावाचकः संख्यावाचकः नियमः तथा अथवा संख्यावाचक शब्दस्य इति भवति कस्य नियमः संख्यावाचक शब्दस्य नियमः इति तथा लेखनीयं संख्यावाचक शब्दानां लिंगानुसारं अथवा लिंगभेदानुसारं नियमः भवति तथा लेखनीयं तत्र किञ्चित् अग्रे भवति तदर्थमेव शार्ट्कट् किम् अस्ति सुलभः मार्गः समस्तपदं संख्यावाचक लिंगभेदनियमः भवन्ति तदर्थमेव एवं लिखामः अस्तु वा धन्यवादः सम्यक्
द्वितीय अभ्यासः कृतवन्तः वा भवन्तः? प्रथमा तिथिः द्वितीया तिथिः प्रथमा तिथौ कोऽपि किमपि पर्वदिनम् अस्ति वा? कोऽपि प्राप्तवान्? प्रथमा तिथौ किमपि नास्ति। किमस्ति? उगादि पर्वदिनं चैत्रशुद्ध प्रतिपादः। सत्यं। गुडिपाड्वा भवति, युगादि इति भवति चान्द्रमान तत्र सत्यम् उत्तमं। वर्षस्य आदिनं तत्र न केवलं तद् दीपावलिसमये बलिपाड्यम् इति वदामः किल, बलिचक्रवर्तिनः दिनं प्रथमादिनं तदपि प्रथमातिथिः तदपि अस्ति, चिन्तनीयं। द्वितीया तिथिः यमद्वितीया। यमद्वितीया अस्तु। अन्य कोऽपि चिन्तितवान्? भवन्तः न चिन्तितवन्तः वा एतस्मिन् विषये? न जानामि महोदय। न जानामि। करणीयम्। इदानीम् एतत् सर्वम् इदानीं तत्र अहं पूर्वमपि उक्तवान्, अमूल्यमहोदय अपि आगतवान् उक्तवान् किल, अक्टोबर् मासे हिन्दू हेरिटेज् मन्त् इति। भाईदूज भाईदूज सत्यं। तत्र सोदरद्वितीया दिनम् इति वक्तुं शक्नुमः तत्र। सो तत्र हिन्दू हेरिटेज् मन्त् इति आगच्छति अक्टोबर् मासे। वयम् आङ्ग्लभाषया सम्यक् वदामः हिन्दू हेरिटेज् मन्त् इत्यादिकं। हिन्दू हेरिटेज् इत्युक्ते किम्? एषः अंशः अपि एकः अंशः किल अस्माकं पर्वदिनानि। आम् अथवा न? यदि वयमेव न जानीमः तर्हि कथम्? एवं कुर्मः। इदानीं भवतां कृते एकं चालेञ्ज्। चालेञ्ज् नाम स्पर्धा आह्वानं। स्पर्धा आह्वानं नाम चालेञ्ज्। सो चालेञ्ज् अस्ति। भवन्तः अस्माकं हिन्दूनां पर्वदिनानि इत्येव। तत्र हिन्दू हेरिटेज् मन्त् भवति किल, हिन्दू हेरिटेज् मन्त् अनेकाः संस्थाः तत्र मिलन्ति, तत्र किमपि कर्तुम् इच्छन्ति। मुख्यतया तत्र सिटी कौण्टी स्टेट् गवर्नमेण्ट्स् सर्वकाराः ये भवन्ति ततः प्रोक्लमेशन्स् प्राप्तुम् इच्छन्ति हिन्दू हेरिटेज् मन्त् अक्टोबर् इति, तेन प्रचारः इत्यादिकं कर्तुम् इच्छन्ति इत्यादिकम्। अनन्तरं मीडिया मध्ये सोशल मीडिया इत्यादिषु तस्य प्रचारः तद् वयं सर्वे कुर्मः। तदतिरिच्य तत्र कार्यक्रमाः अपि भवन्ति। वयं संस्कृतभारत्यां किं चिन्तितवन्तः, अक्टोबर् मासे 4 वीक्स्, अक्टोबर् 2 भानुवासरः आरभ्य शनिवासरः अक्टोबर् 28 पर्यन्तं 28 days 4 weeks 7 days times 4 तथा प्रतिदिनं रात्रौ 9 ईस्ट कोस्ट टाइम 9 to 9:15 हिंदू विषये संस्कृतेन किंचित् प्रसारः इति किमपि भवितुमर्हति। किमिति इतोपि न चिन्तितं। तत्र गणः अस्ति, चिन्तयन्ति। तत्र अत्र केचन प्रायः जानीयुः, ज्योत्स्ना इति काचित् अन्यस्मिन् विभक्तिवल्लरी वर्गे पठति। सा एव तत्र किञ्चित् लीड् स्वीकृतवती अस्ति। इत्युक्ते अन्यानपि तत्र भवन्ति, ते सर्वे चिन्तयन्ति। तत्र भवतां चैलेंज किम् इत्युक्ते, यदि एतस्य वर्गस्य केचन छात्राः तत्र हिंदू पर्वदिनानि इत्येव like a 15-minute presentation यदि भवन्तः कृत्वा दर्शयितुम् इच्छन्ति, अस्ति चैलेंज कर्तुम् इच्छन्ति वा? one of the days in October तत्र किं करणीयम् इत्युक्ते, चिन्तयन्तु कथं तस्य प्रेजेंटेशन् भवितुम् अर्हति इति। भवन्तः जानन्ति एतादृशं प्रेजेंटेशन् भवति चेत् किम्, अस्माकं कृते तु वयं प्रसारयितुम् इच्छामः। अन्य कोऽपि आगच्छति, सः द्रष्टुमिच्छति, तस्य कृते किम् अपेक्षितं? मनोरञ्जनं न भवति चेत् आफ्टर् 2 minutes सः एवं करोति। अवगतवन्तः किल?
सो इत्युक्ते अस्माकं विषयः भवेत् परन्तु मनोरञ्जनदृष्ट्या तस्य प्रस्तुतिः प्रेजेंटेशन् भवेत् तथा करणीयं चिन्तयन्तु सो you are ready to take the challenge Mahodaya. some of you should this are the mean इदानीमेव भवन्तः उक्तवन्तः पर्वदिनानि न जानामि हिन्दू पर्वदिनानि this is a right thing to do एतेन भवन्तः अपि जानन्ति हिन्दू पर्वदिनानि कानि इति अवगन्तव्यं किल अस्माभिः यदि वयमेव न जानीमः कथम् अस्माकं बालाः जानन्ति then gone पर्वदिनानि गतम् अस्माकं तथा भवति तथा मा भवतु अस्तु भवन्तः स्पर्धाह्वानं स्वीकुर्वन्तु पश्यामः अहं ज्योत्स्ना भगिनी वदामि अत्र कोऽपि तस्मिन् विषये लीड् स्वीकरोति वा एतस्मात् वर्गात् कोऽपि नास्ति लीड् स्वीकर्तुम् अस्तु तत्र किमस्ति क्लास् विल् डू अहं न करोमि इति तथा सम्यक् उत्तमं तद् सामान्यः भारतीयः स्वभावः अस्तु अग्रे सरामः प्रथमा तिथिः इति तत्र इकारान्त स्त्रीलिङ्गशब्दः तिथि इति न भवति तिथिः इति भवति विसर्गसहितं ह्रस्व इकारः प्रथमा तिथिः द्वितीया तिथिः तृतीया तिथिः चतुर्दशी पौर्णमी पूर्णिमा इति पौर्णमी इति भवति वा संस्कृतेन न जानामि प्रायः भवेत् इत्येतेषां दिनानां अथवा इत्येतेषु दिनेषु पर्वदिनानि कानि इति तत्र योजयन्तु अथवा चिन्तयन्तु अस्तु सम्यक् तृतीय गृहपाठः कः महोदय जयकृष्ण महोदय 1 तः 19 पर्यन्तं कस्मं योजयित्वा त्रिषु लिङ्गेषु पदानि योजयन्तु च अभ्यासान् कुर्वन्तु 1 तः 19 पर्यन्तं तत्र किम् आसीत् तत्र किं करणीयं तत्र क्रमः इत्युक्ते किम् द्वितीया तृतीया सो संख्या भवति 1 2 3 4 5 6 7 8 तथा तत्र क्रमः इत्युक्ते प्रथमः द्वितीयः तृतीयः इति पुल्लिङ्गे प्रथमा द्वितीया तृतीया इति स्त्रीलिङ्गे नपुंसकलिङ्गे प्रथमं द्वितीयं तृतीयम् इति तथा 19 पर्यन्तं कृतवन्तः वा इदानीं संख्या 6 वदन्तु षष्ठः षष्ठी तत्र षष्ठमं न भवति षष्ठः षष्ठी षष्ठम् इति भवति तत्र मकारः नास्ति अनुस्वारः अस्ति षष्ठं तत्र परन्तु मध्ये मकारः न भवति सम्यक् 15 पंचदशम यदि क्रमः इति भवति 15 यदि केवलं संख्या इति भवति 15 तत्रापि लिङ्गभेदः अस्ति लिङ्गभेदः नाम रूपं तु समानं तावदेव तत्र 15 जनाः अथवा पुरुषाः 15 महिलाः 15 वाहनानि यद्यपि 15 15 15 इति वदामः परन्तु अत्र तु 15 पुरुषाः इति वदामः किल तत्र तु पुल्लिङ्गे अस्ति 15 इति 15 महिला इति वदामः तत्र तु 15 इति स्त्रीलिङ्गे अस्ति 15 वाहनानि इति वदामः तत्र 15 इति नपुंसकलिङ्गे अस्ति अवगतं रूपं समानं
विशेषणम् इति कृत्वा त्रिषु लिङ्गेषु अपि तस्य रूपं भवति, समानं रूपम् अत्र अस्मिन् विषये, अन्यत्र तथा नास्ति। हा, कृतवन्तः किल सर्वे? न कृतवन्तः कुर्वन्तु। यदि न कुर्वन्ति पुनः यथा वालण्टियर् विषये अभवत् किल, क्लास् करोति इति, गृहपाठं क्लास् करोति अन्ये कुर्वन्ति इति भवति। अस्तु, चतुर्थः अंशः कः? अमृताभिमानस्य भाषणद्वयं पश्यन्तु, सम्भाषणसन्देशस्य ग्राहकत्वं पश्यन्तु। अस्तु, अमृताभियानस्य, मानस्य न, अमृताभियानस्य भाषणद्वयं, पुनः तत् एकमेव पदं, नो चेत् भाषण इति तत्र कोऽपि अर्थः न भवति। अमृताभियानस्य भाषणद्वयं पश्यन्तु, भाषणद्वयम् इति अस्ति, तदर्थमेव भाषणद्वयम् अनन्तरं किम् अस्ति? पा इति, पकारः, व्यञ्जनं, तदर्थमेव मकारः न भवति, अनुस्वारः, बिन्दुः तत्र। भाषणद्वयं पश्यन्तु, सम्भाषणसन्देशस्य ग्राहकत्वं पश्यन्तु वा स्वीकुर्वन्तु, किमपि ग्राहकत्वं, ग्राहकन ग्राहकत्वं, तत्रापि अनुस्वारः, मकारः न भवति। अस्तु, कृतवन्तः वा? श्रुतवन्तः भाषणम्? अथवा समयः नासीत्, अथवा गतवन्तः अनन्तरम् एवं कृतवन्तः? करिष्यामि महोदय। कुर्वन्तु कुर्वन्तु, सम्यक् भवति। तत्र यदा भवन्तः गच्छन्ति, यदि सब्स्क्राइब् न कृतवन्तः कुर्वन्तु अपि। तत्र इत्युक्ते तत्र चैनल सब्स्क्रिप्शन् इति वदन्ति किल, तदपि कुर्वन्तु। किमर्थमित्युक्ते ततः अनेके विषयाः आगच्छन्ति। हिन्दू हेरिटेज् मंथ प्रोग्राम भवति किल, तत् सर्वं तत्र भवति, यूट्यूब लाइव स्ट्रीमिंग इत्यादिकं भवति, तदर्थमेव कुर्वन्तु। अस्तु, अत्र सप्तमी विभक्ति पाठः समाप्तः किल, तद् विषये न किमपि लिखितवान् वा सः? अस्तु, भवन्तः सर्वे तत्र अभ्यासपुस्तकं क्षम्यतां, विभक्तिवल्लरी पुस्तके द्वितीया विभक्तितः सप्तमी विभक्ति पर्यन्तं भवन्तः सर्वान् अभ्यासान् कृतवन्तः सन्ति? आं महोदय। अस्तु, गतसप्ताहे सप्तमी विभक्ति विषये वयं पठितवन्तः, कृतवन्तः किल तत्र अभ्यासान्? कोऽपि प्रश्नः इदानीं कस्यापि? न महोदय। अस्तु, सम्यक्। सर्वे अवगतवन्तः सन्ति सप्तमी विषये, प्रश्नः नास्ति, सन्देहः नास्ति। तत्र सन्देहः, प्रश्नः कदाचित् इत्युक्ते सर्वम् वयं सम्यक् कदा न भवति? सन्देहः कदा न भवति, अथवा प्रश्नः कदा न भवति? यदा सर्वम् आगच्छति, यदि अवगच्छामः तदा न भवति। पुनः कदा भवति, कदा भवितुम् अर्हति? यदा हेतुं न गच्छति, यदा वयं किमपि न पठामः तदापि प्रश्नः न भवति। यदि गृहपाठं न कुर्मः, न पठामः, अभ्यासं न समापयामः, प्रश्नः एव नास्ति। किमर्थं? वयं तत्र न गतवन्तः एव। यथा शिशु एकः संशयः अस्ति, मूल्याङ्कः यदि शब्दस्य अर्थः कः? मूल्याङ्कः इति शब्दस्य अर्थः? तत्र तु किं भवति? मूल्याङ्कः इत्युक्ते एकक्षणं वदामि, कुत्र अस्ति? अत्र अस्ति वा मूल्याङ्कः? पश्यतु भगिनी, पश्यतु, मूल्याङ्कः। आङ्ग्लानुवादः मास्तु,
अनुवादः मास्तु, मूल्याङ्कः एतत् मूल्याङ्कः। ओ अस्तु अस्तु मूल्याङ्क धन्यवादः। अत्र तु हा मूल्याङ्कदर्शनं का दर्शयामि। Why? पश्यन्तु धन्यवादः महोदय। मूल्याङ्कः मूल्याङ्कनम् अस्तु वा। एवं यदा भवन्तः अन्यान् संस्कृतं पाठयन्ति, बालवर्गः भवतु प्रौढवर्गः भवतु, कदापि आङ्ग्लभाषे अनुवादं मा कुर्वन्तु, यावत् शक्यते तावत्। इत्युक्ते कदाचित् करणीयं भवति, तत्र भवतु, यत्र यत्र शक्यते तत्र तत्र अनुवादं विना एवं दर्शयन्तु, किमपि कुर्वन्तु, तेन सः अवगच्छतु। अवगतम्? अवश्यम् अवश्यम्। किमर्थमित्युक्ते आङ्ग्लानुवादः पुनः वयं तु मानवाः शार्ट्कट् इच्छामः, सुलभं भवति, परन्तु सः उचितः मार्गः नास्ति। अस्तु, वयम् अग्रे सरामः। तत्र प्रश्नाः न सन्ति चेत् वयम् अग्रे सरामः। इदानीं किं कुर्मः? इदानीम् अत्र कैलिफोर्निया मध्ये 11:57 अस्ति कैलिफोर्निया मध्ये। इदानीं किं कुर्मः? वयं 10 निमेषान् यावत् समयं स्वीकृत्य वयं किञ्चित् लिखामः। यदा किं लिखामः? कोऽपि विषयः भवतु, विषयः इत्युक्ते किमपि स्थानम्, उदाहरणं चिकित्सालयः, भारतम्, अथवा हिन्दूपरम्परा, यत्किमपि, प्रवासः, मम कार्यालये मम कार्यं, किमपि तादृशम्, अथवा इदानीं पर्वदिनम् आगच्छति, गणेशचतुर्थी, किमपि तादृशं किमपि स्वीकुर्वन्तु। स्वीकृत्य भवन्तः तत्र 8 वाक्यानि लिखन्तु। 8 वाक्यानि। प्रतिवाक्यं किमपि मुख्यतया यद् भवन्तः वस्तु कार्यालयः इति चिन्तयन्ति। सो कार्यालयः इत्युक्ते कार्यालयः अथवा कार्यसम्बन्धि पदानि यानि भवन्ति, भिन्नानि पदानि तत्र भिन्नासु विभक्तिषु तेषां रूपाणि भवेयुः, तथा वाक्यानि लिखन्तु। अवगच्छन्ति वा? उदाहरणम्, इदानीं गृहमिति अहं चिन्तयामि। सो एतत् मम गृहं, तत्र किं जातं? का विभक्तिः तत्र गृहमिति? द्वितीया विभक्ति। एतत् मम गृहम् अस्ति इति तत्र किल प्रथमा। भवन्तः इदानीमपि तत्र किं वदामि, ट्रिप्पिङ्ग् आन् नपुंसकलिङ्ग विषये तत्र यथा तद् न भवेत् तद् किञ्चित् चिन्तयन्तु। अहं पुनः पुनः वदामि, नपुंसकलिङ्गे किं भवति? प्रथमा विभक्तौ द्वितीया विभक्तौ समानानि रूपाणि। अकारान्त नपुंसकलिङ्गः वाहनशब्दः, वाहनं वाहने वाहनानि, वाहनं वाहने वाहनानि, परन्तु रूपाणि समानानि, अर्थभेदः तु अस्ति। एकं तु प्रथमा विभक्तिः, गृहम् अस्ति। द्वितीया विभक्तिः, अहं गृहं गच्छामि। तत्र तु अहम् इति प्रथमा विभक्तिः, गृहमिति द्वितीया विभक्तिः तत्र। अवगतं? परन्तु समानं रूपम्, अर्थभेदः अस्ति, तद् ज्ञातव्यं। तथैव किमिति प्रश्नः, उदाहरणं किम् अस्ति? गृहम् अस्ति, तत्र तु प्रथमा विभक्तिः, किम् इति प्रथमा विभक्तिः। मकारान्त नपुंसकलिङ्गः किं शब्दः, किं केकानि, किं केकानि, समानानि रूपाणि, परन्तु अर्थभेदः अस्ति। गोविन्दः कुत्र गच्छति?
क्षम्यतां गोविन्दः किं खादति गोविन्दः फलं खादति फलम् अस्ति प्रथमा विभक्तिः गोविन्दः फलं खादति फलमिति तत्र द्वितीया विभक्तिः तद् ज्ञानम् अपेक्षितं वेरी इम्पार्टेण्ट् द सूनर यू गेट दैट बेटर फॉर यू तद् तत्र सर्वेषां कृते सामान्यतया विभक्ति विषये तदेव ट्रिपिंग पॉइंट अस्ति यावत् पर्यन्तं तद् न अवगच्छामः कष्टम् अनुभवामः वयं तद् प्रथमं भवन्तः अवगच्छन्तु अस्तु वा प्रथमा विभक्ति द्वितीया विभक्ति नपुंसकलिङ्गे समानरूपाणि परन्तु अर्थभेदः अस्ति इति अवगच्छन्तु अस्तु इदानीं किं कुर्वन्तु अहम् उक्तवान् कोऽपि कमपि विषयं स्वीकुर्वन्तु अष्ट वाक्यानि किमर्थं सप्त विभक्तयः प्लस् सम्बोधन अष्ट तथा करणीयं यदि गृहम् इति स्वीकुर्मः गृहम् एतत् मम गृहम् अस्ति मम गृहे 4 जनाः सन्ति गृहे इति का विभक्तिः सप्तमी अभवत् किल गृहम् इति अभवत् गृहे इति अभवत् परन्तु कदाचित् गृह इति उपयुज्य अन्य विभक्तिरूपाणि तत्र वाक्यानि वक्तुं न शक्नुमः संबोधन हे गृह मीन् वक्तुं शक्नुमः परन्तु सम्यक् न भवति तथा तथा अस्ति चेत् तत्र अन्यत् किमपि पदं संबोधने भवितुम् अर्हति उदाहरणं मम गृहे मम बालकः अस्ति तस्य नाम मरुत् अहं मरुतं वदामि हे मरुत् तत्र संबोधनम् अभवत् तथा भवितुम् अर्हति अवगतं गृहशब्दस्य एव संबोधनं भवतु इति नास्ति अन्यस्य कस्यापि शब्दस्य संबोधनं भवितुम् अर्हति परन्तु एकं वाक्यं भवेत् यत्र संबोधनविभक्ति रूपं स्यात् अवगच्छन्ति वा यत् वदामि आं महोदय तथा भवन्तः इदानीं लिखन्तु इदानीं एतद् विश्लेषणे एव 5 निमिषाः गताः 12:02 अस्ति 12:10 पर्यन्तम् 8 निमिषाः 8 वाक्यानि कोऽपि विषयः शीघ्रं लिखन्तु यदा लिखन्ति भवन्तः एकत्र लिखन्तु नोट पेपर सो दट यू कैन टेक पिक्चर एंड सेंड इट टू मी तेन अहं हस्तेन लेखनीयं बाय हैंड लिखन्तु स्पष्टतया लिखन्तु येन भवन्तः फोटो स्वीकृत्य मम कृते प्रेषयितुं शक्नुवन्ति अस्तु वा 8 minutes 12:10 पर्यन्तं वीडियो ऑफ गेट टू वर्क
नमस्ते। नमस्ते महोदय। लिखितवन्तः सर्वे? आम्। finished. उत्तमं। सो भवन्तः किं कुर्वन्तु, तस्य फोटो स्वीकृत्य इमेज मम कृते नाट् इन् द ग्रुप् इण्डिविजुवलि, यदि भवन्तः मम संख्यां न जानन्ति अत्र योजयामि 408 431 0507 अस्तु वा मम संख्या। तां संख्यां प्रति भवन्तः प्रेषयन्तु। अनन्तरं भवन्तः जानन्ति यदा कदापि वयम् एतादृशं वाट्साप् मेसेज् प्रेषयामः, कः प्रेषयति इति नाम लिखतु। नो चेत् तत्र कः किं प्रेषितवान् इति न भवति। गोविन्दः विभक्तिवल्लरी वर्गे पठामि, तत्र किं वदामः, मम वाक्यानि तथा किमपि। अस्तु, सम्यक्। भवन्तः जानन्ति किल, अग्रिम सोमवासरे वर्गः, भानुवासरे वर्गः नास्ति, लेबर् डे। तत्र प्रायः जनाः भवतां गृहे अपि अतिथयः आगच्छेयुः अथवा भवन्तः अपि बहिर्गच्छेयुः। अहमपि तत्र जाह्नवी संस्कृतशिबिरमिति न्यूजर्सी मध्ये भवति, दिनत्रयस्य शिबिरम्, आवासि शिबिरम्। एकत्र प्रायः 250 जनाः आगच्छन्ति। संस्कृतवातावरणं भवति तत् दिनत्रयं। भवती गच्छति वा? अन्य कोऽपि गच्छति वा? गच्छन्ति, अहं गच्छामि। सम्यक्, मिलामः तत्र। सम्यक्, तदर्थं। परन्तु अनन्तर भानुवासरे, इत्युक्ते सेप्टेम्बर् 4 वर्गः न भवति, सेप्टेम्बर् 11 तत्र वर्गः भवति पुनः। तस्मिन् वर्गे परीक्षा भवति, विभक्तिवल्लरी परीक्षा भवति। अस्तु वा? भवद्भिः सर्वैः प्रिपेर् कृत्वा, तदर्थमेव भवतां कृते 2 वीक् प्रिपरेशन् भवति। अद्य आरभ्य सेप्टेम्बर् 10 पर्यन्तं समयः अस्ति। सम्यक् पठन्तु, अभ्यासं कुर्वन्तु, आगच्छन्तु। तत्र तु मिनिमम् 60 टु पास्, नाट् टु 35। अस्तु, वयं गच्छामः अग्रे। तर्हि तत्र सम्बोधन विभक्तिः, तत् वयं पूर्वमपि पठितवन्तः। कुत्र पठितवन्तः? अभ्यासपुस्तके पठितवन्तः। तत्र सेक्शन् 13 इति चिन्तयामि। 13 सत्यं। सेक्शन् 13 मध्ये अभ्यासपुस्तके पुटसङ्ख्या 42 तत्र सम्बोधनरूपाणि सन्ति। तद् वयं पठितवन्तः। तत्र तु रामः इति भवति चेत् राम इति भवति सम्बोधनरूपं। सीता भवति चेत् सीते इति भवति। जानकी इति भवति चेत् जानकी इति भवति। वाहनं वाहने वाहन तत्र सम्बोधनविषये पुल्लिङ्गे नपुंसकलिङ्गे समानं भवति। अकारान्त पुल्लिङ्गशब्दस्य अकारान्त नपुंसकलिङ्गशब्दस्य समानतया तत्र मूलशब्दः यः भवति तदेव। राम इति मूलशब्दः, राम इति सम्बोधने। वाहन इति मूलशब्दः, वाहन इति सम्बोधने अपि भवति। अस्तु वा? इदानीं वयम् अग्रे सरामः, तत्र पठामः सम्बोधनविषये। अत्र मीरा इति काचित् अस्ति। मीरा भगिनी, भवती पठति वा? सम्बोधनम् इति अस्ति। सम्बोधन विभक्ति सप्तमः पाठः, विभक्तिवल्लरी। Oh, okay. I'm just catching up on the class, Mother. I just got back from India. उत्तमम्, उत्तम अवसरः।
गुड ऑपर्चुनिटी टू कैच अप। पठतु इदानीं। Okay. विभक्ति वलरि पुस्तकम् अस्ति वा? Yes, Mahodaya. Yes. so 1 minute, Mahodaya. तत्र सम्बोधन इति अस्ति किल, तद् तं पाठं स्वीकरोतु। कोऽपि वदतु पुटसङ्ख्या का इति मीरा भगिन्याः कृते। 62. 62 पेज नंबर मीरा भगिनी। Mahodaya, I have the book. Page 62 62 yeah. Sambodhanam. Hmm. Ramah, Govindah, Gauri, Lata, इत्यादीनां सर्वेषां शब्दानां संबोधनरूपाणि एकवचने प्रथमा विभक्तिः भिन्नानि भवन्ति। पुनः वदतु। प्रथमा विभक्ति तः किल? प्रथमा विभक्तितः प्रथमा विभक्तितः भिन्नानि भवन्ति। भिन्नानि। तत्र स्थगयतु किञ्चित्। अत्र पश्यन्तु। अत्र यदि पठामः, यदा वयं विभक्तिवल्लरी वर्गे भवामः, विभक्तिविषये पठामः, अस्माकं चिन्तनं किं स्यात्? उदाहरणम् अत्र रामः। रामः इति वयं वदामः किल, यदा पठामः प्रथमं किम् आगच्छेत् अस्माकं मनसि? प्रथमा विभक्तिः एकवचने अस्ति इति अवगतम्। अन्यत् किमपि न। रामः, भगवान् तद् न, किमपि न। रामः इत्युक्ते तद् आगच्छेत्। गोविन्दः, गोविन्द। प्रथमा विभक्ति एकवचनम् इति भवेत्। गौरी, गौरी एक प्रथमा विभक्ति एकवचनं। लता प्रथमा विभक्ति एकवचनम्। इत्यादीनां भक्तिरूपाणि षष्ठी विभक्ति षष्ठी बहुवचनं बहुवचनं षष्ठी बहुवचनं। तत्र उदाहरणं सर्वेषां। सप्तमी बहुवचनं। षष्ठी बहुवचनं सर्वेषाम्। आम् आम् इति आम् इति भवति चेत् षष्ठी बहुवचनं। शब्दानां षष्ठी बहुवचनं। षष्ठी बहुवचनं। संबोधनरूपाणि बहुवचनं। प्रथमा बहुवचनं प्रथमा बहुवचनं। किमर्थं? भवन्ति। कानि भवन्ति? संबोधनरूपाणि भवन्ति इति। तत्र प्रथमा विभक्तौ अस्ति। प्रथमा बहुवचने। एकवचने सप्तमी एकवचने। एकवचने इति अस्ति, सप्तमी एकवचनमिति चिन्तनीयं। प्रथमा विभक्तितः पंचमी पंचम्यर्थे तः। तत्र पंचम्यर्थे। परन्तु यदि तः इति न योजयामः, रूपं किम्? सप्तमी न प्रथम विभक्ति प्रथमा विभक्ति प्रथमा विभक्त्याः प्रथमा विभक्त्याः इत्येव भवति। तत्र अत्र तु विभक्तिः इति इकारान्त, ह्रस्व इकारान्त, न तु जानकी वा दीर्घः न भवति। इकारान्तः स्त्रीलिङ्गः विभक्तिशब्दः। विभक्तिः, विभक्ति, विभक्तयः, विभक्तिं, विभक्ति, विभक्तिः। यथा जानकीः तथा भवति। विभक्त्या, विभक्तिभ्यां, विभक्तिभिः। विभक्तये, विभक्तिभ्यां, विभक्तिभ्यः, विभक्त्याः। तत्र रूपद्वयम् अस्ति। विभक्तेः, विभक्त्याः द्वयमपि। यथा इकारान्त पुल्लिङ्गशब्दः हरिशब्दः हरेः, तथा इकारान्त स्त्रीलिङ्गशब्दस्य अपि रूपाणि भवति। तथैव ईकारान्त जानकी शब्दः जानक्याः तथा अपि भवति।
इट्स् इन् बिट्वीन् तत्र सः शब्दः इकारान्त स्त्रीलिङ्गशब्दः न जानाति shall I go इकारान्त हरिशब्दः अथवा ईकारान्त स्त्रीलिङ्गशब्दः so मध्ये कदाचित् भवति तथा मतेः मत्याः विभक्तेः विभक्त्याः इति रूपद्वयं परन्तु विभक्त्याः इति वयं जानीमः जानक्याः इति तथैव भवतु सुलभं भवति विभक्त्याः तत्र तु विभक्त्याः इति भवति अत्रैव पश्यन्तु प्रथमाविभक्तिरूपम् अत्र अस्ति षष्ठीविभक्तिरूपम् अस्ति प्रथमाविभक्तिरूपम् अस्ति सप्तमीविभक्तिरूपम् अस्ति पञ्चमीविभक्तिरूपमपि अस्ति एकस्मिन् वाक्ये एव अवगतवन्तः वा आम् आम् महोदय न किं विभक्तात् विभक्तात् न भगिनी न विभक्तिः इति स्त्रीलिङ्गशब्दः तत्र तु रामात् इति तत्र पुल्लिङ्गशब्दे भवति तद् भिन्नम् अत्र तु इकारान्त स्त्रीलिङ्गशब्दः विभक्त्याः विभक्त्याः इति भवति विभक्त्याः इति भवति अस्तु मीरा भगिनी अग्रे पठतु द्विवचने द्विवचने बहुवचने च प्रथमा विभक्तिरूपाणि एव संबोधनरूपाणि अपि संबोधनसमये हे भोः अये अयि रे इत्यादीनि अव्ययानि अपि कदाचित् उपयुज्यन्ते सो तत्र किमस्ति द्विवचने बहुवचने च प्रथमाविभक्तिरूपाणि एव संबोधनरूपाणि अपि भवन्ति इत्युक्ते द्विवचने इत्युक्ते तत्र उदाहरणं रामशब्दस्य हे राम हे रामौ हे रामाः इति वदामः तत्र प्रथमाविभक्तिरूपाणि किं भवति रामः रामौ रामाः तो रामौ रामाः इति अस्ति किल द्विवचने बहुवचने प्रथमाविभक्तौ तान् तत् रूपद्वयमेव संबोधन विभक्तौ अपि तत्र द्विवचने बहुवचने भवन्ति हे राम हे रामौ हे रामाः इति अस्तु वा अनन्तरं संबोधन समये यदा संबोधनं कुर्मः तदा वयं हे हे राम भोः राम अये अयि रे अव्ययानि यत्किमपि वयं तत्र योजयितुं शक्नुमः अथवा कदाचित् द्वयमपि अयि भोः अपि वक्तुं शक्नुमः तत्र अनन्तरम् अत्र तु अव्ययमिति कृत्वा कदाचित् एतद् अत्र भोः इति अस्ति उदाहरणं कदा तस्य प्रयोगः कदापि भवितुमर्हति भोः इति तत्र ज्येष्ठः भवतु कनिष्ठः भवतु पुरुषः भवतु स्त्री भवतु बालकः भवतु बालिका भवतु चिन्ता नास्ति यत्र कुत्रापि भोः इति वक्तुं शक्नुमः सामान्यतया रे इति यदस्ति तत्र तु सामान्यतया तत्र मित्रं भवति अथवा अस्माकं अधः अन्य कोऽपि कार्यं करोति तेषां कृते एव रे इति प्रयोगः भवति ज्येष्ठानां कृते रे इति न वदामः तो एवं तत्र संबोधन विषये योजयामः वदामः भगिनी अग्रे पठतु मीरा भगिनी अधः संबोधनरूपाणि प्रथमा विभक्तिरूपतः कः भेदः इति च निर्दिष्टम् अस्ति सो तत्र रूपं भवति प्रथमाविभक्तौ संबोधन विभक्तौ अनन्तरं भेदः कः इति तत्र सूच्यते अस्तु इदानीं तत्र उषा भगिनी भवती पठतु हरि ओम् शीला भगिनी क्षम्यतां महोदय उषा भगिनी भवती पठति वा टेबल पठिष्यामि सत्यं रामः राम
संबोधने विसर्गः न दृश्यते। हाँ, सो विसर्गः नास्ति। गोविन्दः गोविन्द संबोधने विसर्गः न दृश्यते। हाँ, सम्यक्, अस्तु। गोविन्द अस्ति वा? गोविन्द। सो जयन्ती भगिनी, भवती अहं च दक्षिणभारतीयौ, रुषा चवान् भगिनी च उत्तरभारतीय, सो तत्र कदाचित् भेदः भवति, तत्र न गच्छामः। किमर्थमित्युक्ते उषा चिन्तयति न अहं यत् वदामि तदेव सुष्ठु इति सा चिन्तयति, वयं वदामः तदेव सुष्ठु इति, सो तत्र न गच्छामः। अहमपि दक्षिणभारतीय। ओ, भवती अपि दक्षिणभारतीय वा? परन्तु प्रायः भवत्याः कृते उत्तरभारतीय इति स्यात्। किं वदामः, भवती हिंदी भाषां वदति वा? किमपि तथा अस्ति वा? बॉम्बे मुंबई नगरे गतं। मुंबई तु मलयाळी अस्ति, बट तत्र ते वदन्ति सामान्यतः भारते किं वदन्ति, उत्तरभारतं दक्षिणभारतं मुंबई इति स्थानत्रयमिति वदन्ति। तत्र ते वदन्ति किल, मुंबई हिंदी, तत्र हिंदी इति अस्ति, मुंबई हिंदी किञ्चित् भिन्नं तत्र। अस्तु, भवतु नाम, तत्र न गच्छामः। इदानीं श्रीनिवास महोदय, मित्रं सीता। मित्रं मित्र, सीता सीते, मान्या मान्ये। न न न महोदय महोदय, तत्र तत्र तृतीयकालं तदपि पठतु। मित्रं मित्र, संबोधने मकारः न दृश्यते। सीता सीते, संबोधने अन्ते एकारः। प्रथमायां तु आकारः। प्रथमायां तु आकारः, आ सीता, सीते ए इति भवति संबोधने। अत्रापि संबोधनम् अस्ति किल, बोधनं, बा इति अल्पप्राण, ध इति महाप्राण, कदाचित् वयं रिवर्स् कुर्मः, संबोधनम् इति वदामः, तत्र दोषाय। संबोधनं संबोधनं बोधनं बोधनं, बुद्धिः बुद्धिः तथैव, बकारः अल्पप्राणः, बुद्धिः तत्र अल्पप्राण महाप्राण द्वयमपि अस्ति, तद् भिन्नम्। अत्र तु बोधनं संबोधनम् इति। अस्तु, मीनाक्षी भगिनी, मान्या गौरी। मान्या मान्ये, संबोधने अन्ते एकारः। गौरी गौरी, संबोधने ईकारस्य ह्रस्वः। यदा ईकार मीनाक्षी इति भवति, तत्र मीनाक्षी इति ह्रस्वः भवति, तथा। सम्यक्, गौरी गौरी। इदानीम् आगच्छति किल, श्वः श्वः वा परश्वः पर्वदिनं, गौरी पर्वदिनम् अस्ति। तत्र यदा नमस्कारं कुर्मः, हे गौरी मां पातु इति वदामः, हे गौरी। उत्तमं। तर्हि नलिनी भगिनी, भवती पठति वा? भगिनी लक्ष्मीः। भगिनी भगिनी, संबोधने ईकारस्य ह्रस्वः। लक्ष्मीः लक्ष्मी, संबोधने ईकारस्य ह्रस्वः। विसर्गस्य अश्रवणं च। अश्रवणं च। अत्र किं जातं? लक्ष्मीः, अहं पूर्वमपि उक्तवान्, श्रीवाचकशब्दाः याः भवन्ति, अथवा क्षम्यतां, वाचकः शब्दः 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 इति पुल्लिङ्गशब्दः, तदर्थमेव शब्द श्रीवाचकशब्दाः ये भवन्ति, ये इति वक्तव्यं, ये भवन्ति ते तत्र प्रथमाविभक्तौ विसर्गः भवति। लक्ष्मीः, विजयलक्ष्मीः, श्रीः, विजयश्रीः, तथा। सो अन्यत् सर्वत्र ईकारान्त एव, परन्तु अत्र तु किञ्चित् विशेषः, धनं किल, तदर्थमेव सम्पत् विशेषः, विजयलक्ष्मीः इति वक्तव्यम्।
तदेव वयं कदाचित् वयं तत्र श्लोकः अस्ति किल आरम्भे यदा वयं उत्तिष्ठामः प्रभाते कराग्रे वसते लक्ष्मीः इति वक्तव्यं लक्ष्मीना यदा वयं बालान् पाठयामः तथैव पाठयामः कराग्रे वसते लक्ष्मीः करमध्ये सरस्वती तत्र सर्वत्र प्रथमा विभक्ति प्रयोगः तत्र करमध्ये क्षम्यतां करमध्ये तु सरस्वती करमूले तु गोविन्दः प्रभाते करदर्शनं तत्र तु प्रथमा विभक्ति प्रयोगः लक्ष्मीः अत्र वसति सरस्वती अत्र अस्ति अनन्तरं भगवान् विष्णुः अत्र अस्ति इति वदामः अस्तु वा सरस्वती इति सरस्वती एव सरस्वती ईकारान्त सरस्वती हि विसर्गः नास्ति खलु तत्र नास्ति केवलं श्रीवाचक धनवाचक श्रीः लक्ष्मीः तथा अन्यत्र नास्ति अनन्तरं अम्बा इति अस्ति तत्र तु किञ्चित् भिन्नम् अत्र अम्बा इति भवति अत्र तु प्रायः तत्र लिखितं स्यात् अम्ब इति वदामः परन्तु तत्र किं भवति अम्बा इति यदि माता मातृवाचकशब्दः भवति कदाचित् वयं वदामः किल अम्बा इति अस्माकं माता भवति मातरम् अम्बा इति वदामः तत्र तु अम्ब इति भवति ह्रस्वः यदि माता भवति परन्तु काचित् महिला अस्ति तस्याः नाम अम्बा उदाहरणम् अथवा देवी अस्ति तस्याः नाम अम्बा इति अस्ति तत्र तु अम्बे इति वक्तव्यम् अवगतं यथा सीता सीते केवलं यदा माता भवति वयम् अस्माकं मातरम् अम्बा इति पदेन वयं तत्र आह्वयामः तदा तु अम्ब इति वक्तव्यम् अवगतवन्तः वा भेदः विशेषः कश्चित् किमर्थं सः विशेषः न जानीमः प्रायः चिन्तयामि यदा शिशुः अम्बा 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 इति वदति तत्र विशेषतया वत्सः धेनुः भवति धेनोः वत्सः बा इति वदति किल बा इति ततः प्रायः आगतं स्यात् न जानीमः भवतु सः विशेषः अस्तु तो तत्र अभ्यासः भवति कृपया भवन्तः अभ्यासं कुर्वन्तु तथैव अन्तिमः तत्र अध्यायः स्यात् तत्र मिश्राभ्यासः इति प्रायः अस्ति वा तत्र अस्ति नास्ति अस्ति तो तत्रापि तत्र भिन्नानां विभक्तिरूपाणाम् अभ्यासः यथा भवेत् तदर्थमेव तत्र मिश्राभ्यासः तत्र सूचितः तदपि कुर्वन्तु गतसप्ताहे कश्चित् पुरुषः प्रेषितवान् किल चैतन्यः कृष्णचैतन्यः अस्मिन् सप्ताहे काचित् शीला भगिनी भवती डिलीट करोतु मम कृते प्रेषयतु नाट् इन् द ग्रुप् शीला भगिनी अस्ति वा अत्र गतवती वा अस्ति डोंट सेंड द होमवर्क इन द ग्रुप always to me unless I ask you to send it to the group delete कृत्वा मम कृते प्रेषयतु शीला भगिनी सो तत्र का प्रेषयति गृहपाठः कः इति अस्मिन् सप्ताहे केनचित् स्वीकरणीयम् अहं प्रेषयामि अस्तु उषा भगिनी प्रेषयति अस्तु उषा भगिनी लिखतु तत्र प्रथमः अंशः भवति पूर्वतनपाठानाम् अभ्यासान् समापयन्तु इत्युक्ते प्रथमाविभक्तितः सप्तमीविभक्तिपर्यन्तं ये अभ्यास एक्चुअली अत्र प्रथमाविभक्ति नास्ति केवलं तथा वदामि द्वितीयाविभक्तितः सप्तमीविभक्तिपर्यन्तं ये अभ्यासाः सन्ति तान् अभ्यासान् समापयन्तु इति प्रथमः गृहपाठः द्वितीयगृहपाठः तत्र यत् वर्गसमये यत् लिखितवन्तः वाक्यानि लिखितवन्तः
तानि वाक्यानि गोविन्दाय प्रेषयामः, गोविन्दं प्रति प्रेषयामः, गोविन्दं प्रति प्रेषयामः। यदि प्रेषयति इति क्रियापदं भवति तत्र किं वदामः? तत्र द्विधा प्रयोगः भवति। उदाहरणम्, अहं पुस्तकं प्रेषयामि, अहं पुस्तकं श्रीनिवासं प्रेषयामि न, तत्र अर्थः किं भवति? पुस्तकं प्रेषयामि, श्रीनिवासमपि प्रेषयामि इति भवति। तो तदर्थमेव तत्र किं वक्तव्यं? पुस्तकं श्रीनिवासं प्रति प्रेषयामि इति। प्रति इति तत्र उपसर्गः अपि अस्ति, परन्तु अत्र उपसर्गः न भवति, परन्तु तं प्रति तत्र गच्छति इति अर्थः। तत्र अहं पुस्तकं श्रीनिवासं प्रति प्रेषयामि, तत्र श्रीनिवासम् इति द्वितीया एव, परन्तु प्रति इति योजनीयं पृथक् रूपे। अथवा अहं श्रीनिवासाय, चतुर्थी, श्रीनिवासाय पुस्तकं प्रेषयामि। अवगतम्? इदानीं शीघ्रं कोऽपि वाक्यद्वयं वदतु एतादृशमेव, प्रेषयति इति क्रियापदम्। शीघ्रं। दूरवाणीं श्रीनिवासाय प्रेषयति। भवती अहमिति उक्तवती वा अथवा कोऽपि रामः इति उक्तवती वा? श्रीनिवासाय। श्रीनिवासाय सति कः प्रेषयति? दूरवाणीम्, अहं दूरवाणीं श्रीनिवासाय प्रेषयामि। प्रेषयामि, भवती प्रेषयति इति उक्तवती। अस्तु। अहं दूरवाणीं श्रीनिवासं प्रति प्रेषयामि। सम्यक्, अवगतं। परन्तु प्रति इति श्रीनिवासम् अनन्तरमेव आगच्छेत्, न तु दूरवाणीं प्रति, तत्र पुनः अन्य अर्थः भवति। श्रीनिवासं दूरवाणीं प्रति प्रेषयामि इति भवति। इतोपि एकं वाक्यं, भिन्नं वाक्यं, प्रेषयति क्रियापदं। सीता चूडामणिं रामाय प्रेषयति। सीता रामं प्रति चूडामणिं प्रेषयति। हनुमता, हनुमान् तत्र साधनं, हनुमता प्रेषयति, हनुमान् नयति तद्। सम्यक्, उत्तमम्। अस्तु, सो तत्र उषा भगिनी भवती तत्र लिखितवती किल, पूर्वतनाभ्यासान् कुर्वन्तु इति एकः तत्र क्षम्यताम्, एकः अंशः। यानि वाक्यानि लिखितवन्तः तद् गोविन्दं प्रति प्रेषयन्तु इति द्वितीयगृहपाठः अंशः। तृतीय अंशः भवति सम्बोधनविषये मिश्राभ्यासविषये पठन्तु इति अस्ति तत्र। अस्तु वा? अत्र परिशिष्टम् इति किञ्चित् प्रायः किमपि स्यात्, तत्रापि भवतां पुस्तके अपि अस्ति वा? परिशिष्टं नाम अपेण्डिक्स् इति वदामः। इत्युक्ते किञ्चित् अडेण्डम् अथवा किञ्चित् अधिकं तत्र योजितम् अस्ति वा? अस्ति अस्ति। किम् अस्ति? विभक्त्यर्थाः। विभक्त्यर्थाः। अनन्तरं तद् एकमेव अस्ति वा, अन्यतमपि किमपि अस्ति वा? परिशिष्टम् एकमेव? एकमेव अस्ति। विभक्त्यर्थाः काः अथवा के? प्रथमा कर्तरि प्रयोगे कर्तुः प्रथमा विभक्ति भवति। प्रथमा विभक्तौ भवति। कर्तुः प्रथमः, क्षम्यतां, कर्तुः प्रथमा विभक्ति भवति। अस्तु, कर्मणि प्रयोगे कर्मणः प्रथमा विभक्ति भवति। एतत् सर्वं वयम् अनन्तरं पठामः, परन्तु केवलम् अत्र किं पुटे पश्यामः? अन्तिमपाठः मिश्राभ्यासः इति अस्ति, तदनन्तरम् आगच्छति। परिशिष्टम् इति अन्ते भवति। नवषष्टिः 69। ओके, परिशिष्टम्। परिशिष्टं। बालः श्लोकं पठति, बालेन श्लोकः पठ्यते। तत्र वाक्यद्वयं। तत्र तु बालकः एकः एव, श्लोकः इति सः पठति, पठति इति क्रिया,
परन्तु किञ्चित् भिन्नप्रकारेण वयं वदामः। बालकः श्लोकं पठति, बालकेन श्लोकः पठ्यते। यथा आङ्ग्लभाषया अपि अस्ति किल, तत्र किं वदामः आङ्ग्लभाषया, एक्टिव् पैसिव् वाಯ್स् इति वदामः किल, तथैव कर्तरि प्रयोगः कर्मणि प्रयोगः। सो बालकः श्लोकं पठति, पठति, कः पठति? बालकः बालकः किं पठति? श्लोकं पठति। बालकः श्लोकं पठति। अत्र तु किञ्चित् किञ्चित् भिन्नं भवति। पठ्यते, कः पठ्यते? बालिका पठ्यते। श्लोकः पठ्यते कर्मणि, श्लोकः पठ्यते। कर्मणि श्लोकः पठ्यते। श्लोकः केन पठ्यते? बालेन पठ्यते। श्लोकः बालेन पठ्यते इति भवति तत्र। परन्तु तत्र एक्टिव् वाಯ್स् भवतु, पैसिव् वाಯ್स् भवतु, किमपि भवतु, कर्तृपदं कर्तृपदमेव, कर्मपदं कर्मपदमेव, क्रियापदं क्रियापदमेव, तत्र भेदः न भवति। तन्नाम विभक्तिः, विभक्तिरूपं भिन्नं स्यात्, परन्तु तत्र कर्मवाचकपदम् इति वदामः किल, तद् पदं तद् पदमेव। अत्र पुस्तकमित्येव कर्म, बालकः इत्येव कर्ता, पठनक्रिया एव क्रिया। अवगच्छन्ति वा यत् वदामि? आम् महोदय। तत्र वयं वदामः, तत्र एकवारं कर्म क्रिया मध्ये, कर्म क्रिया मध्ये अन्तरं किं महोदय? कर्म इत्युक्ते कर्मपदम्, यत्र कर्मपदम् इति वदामः। क्रिया इत्युक्ते या क्रिया क्रियते तद्। कर्म इत्युक्ते यद् तद् प्राप्तुं या क्रिया भवति तद् क्रियापदं, यद् तेन यत् वयं साधयामः तद् कर्म भवति। तथा तद् किञ्चित् अग्रे गच्छति, तत्र न गच्छामः। अस्तु, इदानीं किं वक्तुम् इष्टवान् अहं? कर्तृपदं कर्मपदं क्रियापदं, कोऽपि प्रयोगः भवतु, तत् पदं तथैव तिष्ठति। यथा एकवारं स्टाम्प्ड् अभवत्, तथा इदानीं कर्मपदं कर्मपदं, तत्र का विभक्तिः भवतु तद् भिन्नम्। अत्र पुस्तकम् इति अस्ति, तद् कर्मपदं, तद् कर्म सर्वदा पुस्तकम्। अनन्तरं बालकः इति तत्र कर्तृपदं, पठति इति क्रिया। परन्तु भिन्नं वाक्यमेकं, पुस्तकं गृहे अस्ति, तत्र तु पुस्तकमिति कर्तृपदम्। अवगतं? किमर्थम्? अस्ति इति क्रिया, किम् अस्ति? पुस्तकम् अस्ति। अवगतं? तत्र तु पुस्तकमिति कर्म न भवति, क्रिया भवति, तत् क्षम्यतां कर्तृपदं भवति, अस्ति इति क्रियापदम्। अवगतं? यदा बालकः तत् पुस्तकं स्वीकरोति पठति, तदा तत् पुस्तकं कर्म अभवत्, तत्र बालकः इति कर्तृपदम् आगतम्। अवगच्छन्ति वा? आम् महोदय। पुस्तकं कर्तृपदम् अस्ति, अस्ति इति क्रियापदम्। अस्तु वा? सो एवमेव तत्र अन्ये तत्र सन्ति। एतत् सर्वं अहं यदि प्रतिवाक्यं स्वीकृत्य वदामि, समयः गच्छति। किमर्थमित्युक्ते अत्र अनेके व्याकरण अंशाः सन्ति, भवन्तः न जानन्ति, मया इतोपि अधिकं विश्लेषणं करणीयं भवति। तदर्थमेव भवन्तः पठन्तु तावदेव। अनन्तरं यदा भवतां प्रश्नाः सन्ति अग्रिमसप्ताहे, इत्युक्ते यदा पुनः वयं मिलामः तदा भवन्तः प्रष्टुं। क्षम्यतां, भवान् अभ्यासः दत्तवान्, इदानीं लिखनीयं। पुनरेकवारं
वदतु महोदय प्रार्थना इति प्रार्थना किं वक्तव्यं गृहपाठः कः इति वा गृहपाठः नास्ति इदानीं वयं कुर्मः अष्टवाक्यानि अष्टवाक्यानि वा न तद् वा Oh, Ashtavakya. The connection samyak nasti mahodaya. Break asti. I don't know if it's for everyone, but or only for me. मम वा न श्रूयते वा Break asti. भवत्याः अस्ति शीला शीला भगिनी भवत्याः। Okay, it's my problem. Okay. इदानीं भवन्तः श्रोतुं शक्नुवन्ति वा मम वचनम् आं महोदय अष्टवाक्यानि सो अष्टवाक्यानि तत्र भवती लिखतु लिखित्वा इमेज् स्वीकरोतु मम कृते प्रेषयतु मम संख्या अस्ति किल 408-431-0507 तत्र प्रेषयतु न तु ग्रूप् गणे मा प्रेषयतु अष्टवाक्यानि इति लैक् रामः अकारान्त पुल्लिङ्गः एकवचन प्रथमा विभक्ति न तथा नास्ति अष्टवाक्यानि इत्युक्ते अहं किम् उक्तवान् एकं विषयं स्वीकरोतु गृहं कार्यालयः भारतं हिन्दू परम्परा मन्दिरं किमपि तथा स्वीकरोतु स्वीकृत्य तदनुगुणम् अष्टवाक्यानि लिखतु यत्र यत् स्वीकृतवती उदाहरणं गृहम् इति स्वीकरोति एतत् मम गृहम् अस्ति तत्र गृहम् इति प्रथमा विभक्तिः अभवत् परन्तु वाक्यम् एतत् मम गृहम् अस्ति एतस्मिन् गृहे 4 जनाः वसन्ति तत्र गृहे इति सप्तमी विभक्ति अभवत् तथा अष्टवाक्यानि प्रति विभक्ति रूपं तत्र भवतु परन्तु कदाचित् गृहमिति स्वीकुर्मः तत्र चतुर्थी विभक्ति गृहाय तत्र सम्यक् न भवति अथवा संबोधन रूपं गृह सो तदा अहं किम् उक्तवान् गृह इत्यत्र गृह इति मास्तु गृहम् इति मास्तु अन्यत् किमपि पदं चतुर्थी विभक्ति रूपं भवतु उदाहरणं मम गृहे मरुत् इति बालकः अस्ति अहं मरुतं हे मरुत् इति आह्वयामि तत्र मरुत् इति संबोधन रूपम् अभवत् अवगतं तथा अष्टवाक्यानि लिखित्वा पेज् मध्ये पिक्चर् स्वीकृत्य मम कृते मम कृते न तु ग्रूप् संघ गणं प्रति न मां प्रति प्रेषयतु अस्तु महोदय बहुनि धन्यवादाः अस्तु तर्हि उषा भगिनी भवती एव लिखति किल सो तत्र परिशिष्टं पठन्तु इति प्रश्नाः सन्ति चेत् अग्रिमसप्ताहे पृच्छन्तु अस्तु वा अनन्तरम् अन्तिमांशः अन्तिमदिने इत्युक्ते भानुवासरे सेप्टेम्बर् कदा 11 परीक्षा भवति तन्निमित्तं सिद्धतां कृत्वा आगच्छन्तु अत्र वयं मङ्गलश्लोकम् उक्त्वा समापयामः सो तत्र यथा अहं पूर्वमपि उक्तवान् किं वासरे महोदय किं डेट् अग्रिमसप्ताहे वर्गः नास्ति अनन्तरसप्ताहे सण्डे तत्र सेप्टेम्बर् 11 सो तर्हि किं वदामि तत्र हिन्दू हेरिटेज् मन्त् इति यदस्ति तत्र भवन्तः साहाय्यं कुर्वन्तु सः एकः विषयः तथैव वयं तत्र अत्र मीनाक्षी भगिनी इति अस्ति सा गतवर्षे आन्लैन् माध्यमेन बालानां वर्गाः आसन् बालवर्गं पाठितवती यद्यपि सा द्वितीयवर्गे पाठयन्ती आसीत् मीनाक्षी भगिनी भवत्याः अनुभवः कः सम्यक् आसीत् वा
अत्यंत उत्तमं महोदय, अहम् अत्यन्तं मोदां तुष्यामि। So कियन्तं समयं दत्तवती? How much time did you spend? प्रति On an average. सप्ताहे 1 घण्टा पर्यन्तं कक्ष्या भवति, अभवत् प्रति सप्ताहम्। अतः 1 घण्टा पर्यन्तम् एव किञ्चित् प्रेप् वर्क् अपि भवति, मेबी 15 to 20 minutes per week, 1 घण्टा पर्यन्तं कक्ष्या. So that's all it actually including prashikshanam, meeting and everything, 2 hours per week iti vadama. Yeah, Mahodaya. But every week we were not meeting every week also. It is only maybe once. About 90 minutes. 90 minutes. And it was very exciting because the children it is so much fun to be working with children. And it was a very enjoyable and a rewarding experience for me. उत्तमम्. Online मध्ये भवति वा? एतत्तु आन्लैन् माध्यमेन एव वदामः। तत्र वयं पुनः तादृश आन्लैन् माध्यमेन बालानां कृते वर्गाणाम् आयोजनं कर्तुम् इच्छामः, परन्तु तथा कर्तुं कार्यकर्ताः न सन्ति. We don't have any people to conduct those classes. I will volunteer, Mahodaya, for that. For children's classes, you can always count me in. Okay, Meenakshi Bhagini, Jayanti Bhagini, Sheila Bhagini. अस्तु, एवं कुर्वन्तु। इदानीं तु तत्र नामानि अहं 4084310507 अस्ति किल, तत्र भवन्तः वदतु, सूचयन्तु. We can when you send your homework, you can तत्र homework नाम तत्र एतदस्ति किल, वाक्यानि तत्रैव भवन्तः लेखितुं शक्नुवन्ति। मम नाम जयन्तिः, मम नाम मीनाक्षी, अहं मम होम्वर्क् अत्र अस्ति, अहं बालवर्गमपि पाठयितुम् इच्छामि, किं करणीयम् इति पृच्छन्ति चेत् भवतां नामानि स्वीकरोमि, अनन्तरं वयं ततः अग्रे सरामः। अस्तु वा? तत्र जनाः अपेक्षिताः सन्ति। यथा भगिनी उक्तवती, बालान् पाठयितुं बहु किं वदामि, ज्ञानं संस्कृतम् अपेक्षितं, परन्तु PhD न आवश्यकं। तत्र केवलं बालान् कथं पाठयामः इत्यादिकम्, अनन्तरं यत् किं पाठनीयं, कथं पाठनीयं सर्वं वयं सूचयामः। We going to train you, we'll give you, provide you the work, everything. केवलं भवद्भिः यत्र भवन्तः भवन्ति किल गृहे, ततः Zoom द्वारा आगत्य पाठनीयं भवति। सत्यं Zoom द्वारा आन्लैन् माध्यमेन बालानां संस्कृतपाठनं तावत् सुलभं न, इत्युक्ते नाट् एफेक्टिव् तथा वदामि। सुलभम् अस्ति एकरीत्या, परन्तु अभिमुखं पाठयामः चेत् भिन्नः विषयः किल, सम्यक् भवति। परन्तु यत्र अभिमुखवर्गः भवितुं न अर्हति, तत्र something is better than nothing इव तथा वयं कुर्मः इति। किमर्थम् इत्युक्ते कदाचित् मोण्टाना, तत्र कश्चित् हिन्दू कुटुम्बः, तत्र कश्चित् बालः पठितुम् इच्छति, परन्तु मोण्टाना मध्ये अस्माकं वर्गः नास्ति, किं कुर्मः? आन्लैन् माध्यमेन कुर्मः। अस्तु, अत्र कृपया सूचयन्तु, मङ्गलश्लोकम् उक्त्वा समापयामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। शुभं, पुनः मिलामः। धन्यवादः। धन्यवादः महोदय।